शुकम् वरधरं विष्णुं शशिवर्णं चतुर्भुजम् प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशन्ते व्यासं वसिष्ठनप्तारं शक्तेोत्तमकल्मषम् पराशरात्मजं वन्दे शुककाकं तपोनिधिम् व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै निजये वासिष्ठाय नमो नमः अधिकाराय शुद्धाय नित्याय परमात्मने तदैकरूपरूपाय विष्णवे सर्वजिष्णवे यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे ॐ नमो विष्णवे प्रभविष्णवे श्रीवैशम्पाय उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिरम् किमेकं किमेकम् लोके किम् वाप्येकम् परायणम् सुवन्त कङ्कमच्चन्तप्राप्नु शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात् श्रीभीष्मोवाच जगत्प्रभुम् देवदेवमनन्तम् पुरुषोत्तमम् सुवन्नाम सहस्रेण पुरुषस्तततोत्थितः तमेव चा नित्यम् भक्त्या पुरुषमव्ययम् ध्यायन्स्तुवन् नमस्यं शयजमानस्तमेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् श्लोकाध्यक्षम् स्तुरन्नित्यम् सर्वदुःखातिको भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् श्लोकनाथम् महद्भूतम् सर्वभूतभवद्भवम् केष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षम् तवैरत्यैन्नरस्तदा परमम् यो महत्तेजः परमम् यो महस्तपः परमम् यो महद्ब्रह्म परमम् यः परायणम् पवित्राणाम् पवित्रम् यो मङ्गलानाम् च मङ्गलम् दैवतम् देवतानाम् च भूतानाम् यो मेहक्रिया यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिंश्च प्रलयम् यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रम् मे शृणुपापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिपरिगीतानि तानि भक्ष्यामि भूते ऋषिर्नाम्नाम् सहस्रस्य वेदव्यासो महामुनिः छन्दो तथा देवो भगवान् देवकी सुतः अमुताम् शुद्धवो बीजम् शक्तिर्देवकी कृतामाहृदयम् तस्य शान्त्यर्थे विनियुज्यते विष्णुम् जिष्णुम् महाविष्णुम् प्रभुविष्णुम् महेश्वरम् अनेकरूप दैत्यान्तम् नमामि पूर्णोत्तमम् अस्य श्रीविष्णोर्दिव्यसहस्रनामस्तोत्र महामन्त्रस्य श्रीवेदव्यासो भगवान् ऋषिः अनुष्टुच्छन्दः श्रीमहाविष्णुः परमात्मा श्रीमन्नारायणो देवता अमृतांशूद्भवो भानुरिति बीजम् श्रेष्ठेति शक्तिः उद्भवः क्षोभणो देव इति परमो मन्त्रः आधर इत्यत्रम् प्रथङ्गपाणिरक्षोभ्य इति नेत्रम् कृतामासामजस्वामेति कवचम् आनन्दम् परब्रह्मेति योनिः ऋतुः सुदर्शनकाल इति दिग्बन्धः श्रीविश्वरूप इति ध्यानम् श्रीमहाविष्णु प्रीत्यर्थे सहस्रनामजते विनियोगः ध्यानम् श्रीयोजङ्गस्प्रदेशे शुचि मणि मौक्तिकानाम् माला सुप्तासनस्य शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तबीयूषवर्षैः आनन्दीन पुण्यादरि नरिण गदा शङ्ख पाणि मुकुन्दः गुःपादौ यस्य नाभिर्भिरसुरनिलश्चन्द्र सूर्यौ च नेत्रे कण्णावाशा दहनो यस्य वास्तेयमद्भिः अन्तस्थम् यस्य विश्वम् सुरनरखग चित्रं रं रम्यते तं त्रिभुवन विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजन शयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगन सदृशं मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमल नयनम् विष्णुम् सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासम् श्रीवत्साङ्गं कस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुञ्जरीकाय दाक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् नमस्तमस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसि रुहेक्षणम् हारवक्षस्थलशोभिकौत्सुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेम सिंहासनोदरी पाति नमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षम् ऋक्मिणी सत्यभामाभ्यां च हितं कृष्णमाश्रये विश्वं विष्णुं भूतभव्य भूतभव्यभवत् दृत प्रभुः भूतदृग्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदाम् नेता प्रधानपुरुषेश्वरः स्नारसिंहवपुश्रीमान् केशवः पुरुषोत्तमः सर्वश्च शिवस्थानुर्भूतादिर्निधिरं व्ययः स्वम्भवो भव नो प्रभव प्रभुरीश्वरः स्वयम्भूष्यम्बुराजित्य पुष्टराक्षोमः स्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषि केश विश्वकर्मा मनुस्पष्टात्थविष्ठस्थविरोद्ध्रुवः अग्राशैशाश्वत कृष्णो रोहिताक्षप्रदर्दनः प्रभूतस्त्रिक सुब्धाम पवित्रम् मङ्गलम् परम् ईशानप्राणद प्राणो ज्येष्ठश्रेष्ठप्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुराधर्ष कृतज्ञकृतिरस्मवान् सुरेशः शरणम् शर्म विश्वरेत प्रजा भवः अधः संवत्सरोग्यानप्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः कृशा कपिरमेयात्मा सर्वयोगविनिसृतः वसुर्वसुमनास्तत्यस्तमात्मा संविदस्तमः अमोघपुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहु शिरा भूर्विश्वयोश्रुतिश्रवाः अमृत शाश्वतस्थानुर्वरालोहो महातपाः सर्वदर्वविद्वानुर्विश्वरवित्तमिः लोकाध्यक्षसुराध्यक्षो धर्माध्यक्ष कृता कृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंशश्चतुर्भुजः भ्राजिष्णुर्भोजनम् भोक्ता सहिष्णुर्जगदादिजः अनभो विजयो चेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशु रमोघस्तु अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यस्तदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्मद्युतिः महा अनिदेश्य वपुश्रीवानहे आत्मा महादृभृति महेश्वासो मही भक्तः श्रीनिवासस्तसङ्गतिः अनिरुद्धस्सुरानन्दो गोविन्दो गोविदम्पतिः मरिचिद्धमनोऽहंसः भुजगोत्तमः अमृत्युः सर्वदृक्सिंहत्सन्धाता सन्धिमान् स्थिरः अजो धुङ्घास्ता विश्वुदात्मा सुराविह गुरुर्गुरुतमो धाव सत्यः सत्यपराक्रमः निमितो निमिष सग् वाचस्पतिरुदारधीः अग्रणी ग्रामणी श्रीमान्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षत् सहस्रवार आवर्तनो निवृत्तात्मा संवृतस्त्वम् प्रवर्जनः अगस्संवत्तकोधन्धिरहिरोधरणीधरः सुप्रसादप्रसन्नात्मा विश्वविश्वभुक् विभुः तत्सक्ताधस्तु तत्साधु जन्धुर्नारायणो नरः असङ्ख्येयोप्रमेयात्मा विशिष्टशिष्टकृत्युजिः सिद्धार्थ सिद्धसङ्कल्पसिद्धिसिद्धिधाधनः वृषाही वृषभो ब्रिशा विष्णुर्वृषपर्वा वृषोदरः वर्ध्वनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्नि महेन्द्रो वसुधो वसुः नैकरूपो बृहद्रूप शिपिमिष्टप्रकाशनः ओजस्तेजोद्युतिजरप्रकाशात्मा प्रतापणः वृद्धस्पष्टाक्षरो वंसश्चन्द्राम् शुर्भास्कर अमृतांशुद्भवो भानुश बिन्धुः सुरेश्वरः औषधम् जगतत्सेतु सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदप्रभुः युगादिकृद्युगाभक्तो नैकमायो अदृश्यो व्यक्तरूपश्च सहस्रजितन्तजित् इष्टो विशिष्टश्चिष्टे च शिष्ट शिखन् जी रघुषो क्रोधः क्रोधकृतक्ता विश्वबाहुर्महीधरः अच्युतप्रतिथप्राणप्राणदोगासवानुजः अपाम् निधिरधिष्ठानमप्रमत्त प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः स्वासु बृहद्भानुराजिदेवः पुरन्दरः अशोकस्तारणस्तारशूरश् शौरिर्जनेश्वरः अनुपूरश्च तावत्त पद्मीपद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मलब्धशरीरभृत् महर्भिर्वृद्धो वृद्धात्सा महाक्षोगरुडध्वजः अरुलश्शरभो भीमत्समयज्ञो हरिधरिः सर्वलक्षणलक्षण्यो लक्ष्मीपान्तमितिञ्जयः तिक्षरोहितो मार्गो हेतुर्गामोदरस्थः महीधरो महाभागो वेगवानविदाशनः उद्भवः क्षोभणो देवः श्रीगद्भक्पर्णेश्वरः करणम् कारणम् कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानसंस्थानस्थानदो ध्रुवः मो विरामो विरतो मार्गो नेयोनयोनयः ने ने वीरः शक्तिमताम् श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुषप्राणप्राणदप्रणवक्रतुः हिरण्यगर्भशत्रुघ्नो व्याप्तो वायुरघोक्षयः ऋतुस्तु परिग्रह परमेष्ठीपरिग्रह उग्रसंवत्तरो दक्षो विश्रामो विश्वदक्षिणः थावरस्थानुप्रमाणम् बीजमव्ययम् अर्थो नो महाकोशो महाभोगो महाधनः अनिर्विणस्थविष्ठो भूर्धर्म यूपो महामखः नक्षत्र हेमिर्नक्षत्रे क्षमः क्षामः समीहनः यज्ञैद्यो मेज्ञश्च क्रतुः सत्वं तराङ्गलिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोद्यानमुत्तम् सुव्रतस् सुमुखत् सूक्ष्म सुघोषत् सुखरस्वृदि मनोहरो जि तक्रोधो वीरबाहुर्विदारणः स्वापन स्ववशो व्यापीनैतात्मा नैकर्म कृतिरोवक्तलो वक्त्री रक्तभोधनेश्वरः धर्म कुब्धर्मीमक्षरम् अभिज्ञाता सहस्रांशुर्विधाता कृतलक्षणः प्रभस्ति देविस्तत्तस्तत्सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः पुत्रो गोपदुर्गोप्ताज्ञानः सोमपो मृतसोरु सत्तमः विनयो जय सत्यसन्धो दासाघटत् सत्त्व जीवो विनयि दासाक्षी मुन्दो निरविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्घ स्वाभाव्यो मित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्मात्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवरत्र दशाध्यक्षो महाशृङ्गकृतान्तकृते महावराहो गोविन्द सुषेणः कनकङ्गिनी दुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः मेधा स्वाङ्गो जिरकृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षपुष्कराक्षो महामनोः भगवान् बरहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यसहिष्णुर्गतिसप्तमः धन्वा खण्ड परशुद्धारुणो द्रविणप्रदः दिवस्पृक् सर्व वाचस्पतिरयो निजः कृपामाधामद्राम निर्वाणम् भेषयम् बृहत् संन्यासकृक्षमशो निष्ठा शान्तिः परायणम् शुभाङ्गशान्ति दक्षिष्टा कुमुद कुवलेशयः गोहितो गोपदे प्रोक्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तास्मा संक्षेप शिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीर श्रीर श्रीनिवास श्रीनिधि श्रीनिभावनः श्रीधर श्रीकर श्रेयः श्रीमाल्लोकत्रयाश्रयः स्वक्षस्वङ्गश्चकानन्दो नन्दि ज्योतिर्गणेश्वरः विजिदात्मा विधेयात्मा तत्कीर्तिच्छिन्न संशयः पुरीर्णः सर्वतश्चक्षुरनीश्वतः स्थिरः भूषयो भूषणो भूतिर्विशोकच्छोकनाशनः अच्युष्मानच्चित् कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्युम्नोपित विक्रमः कालनेमिनिभावीरशौरीशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवक्केशिहा हरिः कामदेवः कामपालः कामी कान्तकृतागमः अनिर्देश्य वपुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्म नृद्ब्रह्म ब्रह्म ब्रह्म निवर्धनः ब्रह्म ब्रह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकमो महाकर्म महातेजामहोरगः महाकतुम् महायज्ञ महायज्ञो महाहविः संयत् प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरणामयः मनोजवस्तीथगरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमनाहविः सज्जतिस्तत्कृतिस्तत्ता सद्भूतिस्तत्परायणः शूरसेनो यदुश्रेष्ठस्सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वा सुनिलयो नलः दहा दत्पदो धृत्वा बुद्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त मूर्ति शतानः एवो नैकस्थवं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चङ्गनाङ्गली वीरः वृषभः शून्यो धृता क्षीरजरश्चरः अमाने भारदो मान्यो लोक स्वामी सुमेधा मेधयो धन्य सत्यमेधाधराधरः तेनो वृषोऽभ्युतिधरः सर्वशत्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैक शृङ्गो गराग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावक्तो निवृत्तात्मा दुर्जयो दुरविक्रमः दुल्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकतारङ्गतन्तुस्तम् सुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रक्तनाभः सुलोचनः अस्तो वाजसनः शृङ्गी जयन्तः सर्वविद्यः सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाह्रदो महागर्तो महाभूतो महानिधिः कुमुदकुन्द्र पद्यन्यपावनो नियः अमृताचोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभस् सुध्यः शत्रुजिच्छत्रुतापनः यद्रोधो दुम् वरोष्ट्रक्षाणूरान्ध्रैषूदनः सहस्राश्चित् सप्त ऋ सप्तैः सप्तवाहनः अमूर्तिरन् भोचिन्त्यो भय हृद्भयनाशनः अनुबृहत् शस्थूलो गुणनिर्गुणो महान् अजदत्स्वधस्वास्य प्राग्वं शोभंश वर्धनः भारभित्कथितो योगी योगीशसर्वकामदः आश्रमश्रवणः क्रामः सुपर्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दहयिता दमः अपराजित सर्वसहो नियन्त्राणि यमो यमः सत्त्ववान् तात्विकसत्यः सत्यधर्मपरायणः अभिप्रायप्रियाहोहप्रियकृत्यवर्धनः विहाय स ग्योति सुरुचिक्कुतुः विहुः कविर्विलोचनः सूर्यकविदारः अनन्तोऽभूत बुद्धोक्ता सुखदो नैकजोग्रजः अनिर्विन्नत्सदामर्षी लोकाधिष्ठानमद्भुतः सनास्तनातनतमः सना कपिलः कपिरं स्वस्ति गः स्वस्ति कृत् स्वस्ति स्वस्ति भुक्त्वस्ति अरो दक्षिणः अरोगः कुण्डली चक्री विक्रम यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरपेश लो दक्षो दक्षिणः क्षमिणाम् रिदुत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तर उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्रनाशनः वीरः रक्षः सन्तो जीवनपर्यवस्थितः अनन्तरूपोऽनन्तश्रीर्जितमन्युर्भयापहः चतुरश्रो गभीरात्मा गिरिजोऽव्यादिजोधिजः अनाधिर्भूर्भुवो लक्ष्मी सुवीरो रुचिरङ्गदः जननो जन जन्मादिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासप्रजागरः ऊर्ध्वरस्तचार प्राणरप्रणवत्प्रणः प्रमाणम् प्राणनिलय प्राणभृप्राणजीवनः तत्त्वम् तत्त्वविदेकात्मा जन्म मृत्युजरातिगः यज्ञो यज्ञपदि यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञवृद्यज्ञकृत्यज्ञी यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत्यज्ञह्यवर्णवन्नाद एव च आत्मयो निःस्वयम् जातो वैखानसामगायनः देवकी नन्दन स्रष्टाक्षितीश पापनाशनः शङ्ख तथाङ्गपाणि रक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधों नमयति परमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु परमाली गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु ी गरीशाङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु इदम् कीर्तनी यस्य केशवस्य महात्मनः नाम्नाम् सहस्रम् दिव्यानामशेषेण प्रकीर्तितम् ययिदम् श्रृणुयान् नित्यम् यश्चापि परिकीर्तये न शुभम् प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्त ब्राह्मणस्य क्षत्रियो विजयी भवेत् वैश्य क्षुद्र सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चखमाप्नुयात् कामानवाप्नुयात् कामी प्रजासि च प्रिया भक्तिमान्य स सहस्रम् वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यश प्राप्नोति विपुलम् याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमम् न भयं क्वराप्नोति वीर्यम् तेजश्च विन्दति भवत्य बलरूपगुणान्वितः बहरूपगुणान्वितः रोगात्तो मुच्यते रोगाद्बद्धो मुच्यत बन्धनात् भयान्मुच्चेत भीतस्तु मुच्येतापन्न आपदः दुर्गाण्यतितरत्याशु पुरुषः पुरुषोत्तमम् सुवन्नाम नित्यम् भक्तिसमन्वितः वासुदेवाश्र यो मत्यो वासुदेवपरायणः सर्वपापविशुद्धात्पायातिर्ब्रह्मसनर्तनम् प्रवासुदेव भक्तानामशुभम् विद्यते क्वचित् जन्म मृत्युजराव्याधिभयम् नैवोपजायते इमं तवमधीयानः श्रद्धा भक्ति समन्वितः। श्रीधृति स्मृतिकीर्तिभिः न क्रोधो न च न लोभो न शुभामतिः भवन्ति कृतवृण्याणाम् भक्तानाम् पुरुषोत्तमे दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वम् सयक्षोरजराक्षसम् जगत्पशे वत्ततेदम् कृष्णस्य स जराचरम् इन्द्रियाणि मनोबुद्धिस्तत्त्वम् तेजोबलम् धृतिः वासुदेवात्मकान्याहुः क्षेत्रम् क्षेत्रज्ञ एव च सर्वागमानामाचार प्रथमम् परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयपितरो देवा महाभूतानि धातवः जङ्गमा जङ्गमम् चेदम् जयन्नारायणोद्भवम् योगो ज्ञानम् तथा साङ्ख्यम् विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानमेतत् सर्वम् जनाद् एको विष्णुम् महद्भूतम् पृथद्भूतान्यनेकषः स्त्रीलोकान् व्याप्य भूतात्मा भुक्ते व्ययः इमं स्तवं भगवतो विष्णो व्यासेन कीर्तितम् परे व्ययिच्छेत् पुरुष श्रेयत् प्राप्तुं सुखानि च विश्वेश्वरमयं देवं जगत् प्रभुवव्ययम् भजन्ति ये पुष्कराक्षं लते यान्ति पराभवम् लते यान्ति पराभवम् उन्नमयति अर्जुनोवाच पद्मपत्रविशा पद्मनाभसुरोत्तम भक्तानामनुरक्तानाम् त्राता भवजनार्जना श्रीभगवानुवाच माम् नाम सहस्रेण स्तोतुमिच्छति पाण्डवा सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयोन्नम इति यम् सर्वभूतनिवासोऽ वासुदेव नमोस्तुते वासुदेव नमोस्तु इति पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकम् पठ्यते पण्डितैर्नित्यम् श्रोतुमिच्छाम्यहम् प्रभो ईश्वरो श्रीराम राम रामेति रमे रामे मनोरमी सहस्रनाम चतुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमी सहस्रनाम चतुल्यं रामनाम वरानने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम चतुल्यं रामनाम वरानने नमो नमः इति ब्रह्मोवाच नमोत्रय सहस्रमूर्तये सहस्र पादाक्षि सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः सहस्रकोटियुगधारिणे नमो नमः सञ्जय उवाच यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीविजयो भूतिर्ध्रुवानि मम श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मा ये जना पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमम् अहम्यहम् परित्राणाय राधूनाम् विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय सम्भवामि युगे युगे आर्ताभिषण्णा शिथिलाश्च भीता घोरेषु च व्याधिषु वर्तमाना संकीर्त्य नारायण शब्दमात्रं विमुक्त दुःखाः सुखिनो भवन्तु कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणाय इति समर्पयामि